Yes. It will be simply on. I'll be listening. Okay. Or I have to recite. Yes. Four. Chapter Okay. 4. Okay. Okay, Mataji. Dikshit is doing the 3. No, he used to come long back. Now he's again. Correct, no? His name is Dikshit. Yes, Mataji. Yes. And 6 is not allotted to anybody. Means that place is Khali. As soon as Saujanya comes, you can leave, no? And according to me, all those who have the PDF can understood, manage like that. Yes, Mataji. Shall I share, Mataji? Yes, Mataji. Just a minute. I'm making you. All of you have joined. Hare Krishna, Dikshit. You can start with Mangalacharan. Hare Krishna, yes, Mataji. Yes. Om Jnana-timirandasya Jnananjana-shalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namah. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupa Katha Datati Papatantikam Vandeham Shri Guru Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sagana Raghunathan Vitam Tam Sajivam Sadvaitam Savadutam Parijana Sahitam Shri Krishna Chaitanya Devam Shri Radha Krishna Padan Shagana Lalita Shri Vishnakan Vinamscha हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत। ध्यान दीजिए, सभी अतिथियों से निवेदन है कि अपने बड़े बैग को सीट के ऊपर वाले सामान हरि प्रिय। जय श्री कृष्णा चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा माता जी। Krishna. We'll start with chapter 1. Attention, please. 1 second, and I wanted to ask Dikshit and that after chapter 2, 21 ke baad, can you recite, beta? Yes, Mataji. From which verse? Like I'll read up to 20 because I've given my name and I'm like, I don't want to quit like that. But my husband is not well. I can I want to continue. be near him. I'll continue it. Okay? हाँ, ऐसा. Okay, Mataji. So chapter 1, Nalini Mataji, start. Yes, Mataji. Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Shri Paramatmane Namaha. Atah Arjuna Vishada Yogo Nama Pradhamodhyayah. Dhritarashtra Uvacha Dharmakshetre Kurukshetre Samaveta Mamakah Pandavaschaiva Kimakurvata Sanjaya. Sanjaya Uvacha Drishtva tu Pandavanikam Vyudham Duryodhanastada Acharyamupasangamya Raja Vachanam Abravit Pashyaitam Panduputranam Acharya Mahatim Chamum Vyudham Drupada Putrena Tavasishyena Dhimata Atra Shura Maheshvasa Bhimarjuna Samayudhi Yuyudhano Viratascha Drupadascha Maharataha दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च सैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान् निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तदैव च अन्ये च बहवः शूरा मदत्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः
अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पनवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेतैर्हरयुक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्खान् दद्मुः पृथक् पृथक् सघोषो धातराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युता यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितं कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यते योत्स्यमानानवेक्ष्येऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः पितॄनदपि पितामहान् आचार्यन् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तदा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तां समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्णं युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामत्ते काङ्क्षितं नो राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्य पितरः पुत्रा तथैव च पितामहः मातुला श्वशुरा पौत्रा श्याला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानात्ततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः
दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यते यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे श्री श्री राधा गोविंद की जय। धन्यवाद माता जी। हरे कृष्ण। Vasanti Mataji, you're doing that. वो screen sharing कर रहे हो? Are you? Actually, Mataji said like from 8:30 till 8:30 you will take it. What happened? Okay, if shall I do, Mataji? Yeah, means actually I don't need, but set it. I'm beginning to read chapter 2 and 21 के बाद this Okay. boy is doing it. Dikshit, he's there, no? Yeah, Mataji. Yes, I'm. Okay, then 3 also you're Yes, doing, Mataji. right? 4 Nalini is doing, 5 Dikshit is again doing, correct? Yes, Mataji. Yeah. Then 6 is Khali. I don't know who knows to read it well, because I won't be attentive here after a short time, no? Like Okay, if no one is there, I'll continue, Mataji. huh? Yes, If suppose no now one no is there to recite, I'll continue. you pay attention, okay? Yes, Mataji. So I start. ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ द्वितीयोऽध्यायः। संजय उवाच तन्तता कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषिजन्तमिदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टस्वर्गम्य अकीर्तिकरमर्जुन क्लेबं मास्मं गमः पार्थ नैतत्त्वयुपपद्यते श्रुद्रं हृदय दौर्बल्यं त्युक्तो वित्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणै च मधुसूदन इषुभिः प्रतियोत्मि पूजार्हा वरिसूदन गुरून् हत्वा निह महानुभावान् श्रेयो भोक्तिं मैच्छमपीह लोके हत्वार्थकामास्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैताद् विघ्नं कतरन्नो गरियो यद्वा जयेम यदि नावो न जेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसमूढचेताः यच्छ्रेयसा निश्चितं ब्रूहि तन्मे श्रियस्तेऽहं शादिमान् त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्याद् मुच्छोष न मन्द्रिये याणाम् अवाप्य भूमावसपत्रमृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्ता ऋषिकेशं गूढाकेश परन्तप न योत्सि इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषिदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यान्
वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः न त्वेवाहे जातु नासन् न त्वन्नेमे जनाधिपा न चैव न भविष्याम सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारे यौवनै जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शस्तु कौन्तेय शीतोष्ण सुख दुःखदा आगमापायिनो नित्यास्तास्तितिक्षस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोमृतत्वाय कल्पते नास्तो विद्यते भावो न भावो विद्यते सतः उभयोरूपि दृष्टान्तस्त्यनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमवयस्यस्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यसोक्ता शरीरिणः अनाशिनो प्रेमयस्य तस्माद्दुध्यस्व भारत य एन वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. Yes. वेदः विनाशिनं नित्यं येनम् अजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकं पाशांसि जीर्णानि यथा विहाय नावानि गृह्णानि नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि शम्याति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक न चैनं क्लेदयन्त्यापो न शोष्यति मारुत अच्छेद्यो अयम् अदाह्यो अयम् अक्लेद्यो अशोष्य एव च नित्यसर्वगतस्थाणुरचलोऽयं सनातन अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हृद्ध्रुवो मृत्युर्ध्रुवं जन्मामृतस्य च तस्मादपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमाद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्य आश्चर्यवच्चैनम् अन्य शृणोति श्रुत्वाप्येनं वेदना चैव कश्चित् देहि नित्यमवत्तोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मानपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्यादि युद्धया श्रेयोऽन्यात् क्षत्रियस्य न विद्यते यादृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखी न क्षत्रिय पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययं सम्भावितस्य च कीर्तिर्मरणाद् अतिरिच्यते भयाद्रणाद् उपरतं मांस्यन्ते त्वं महारथ येषं च त्वं बहुमतो भूत्वा यस्यसि लाघवम् अवच्यवादां च बहून् वदिष्यन्ति तत्तव हिता निन्दन्तस्तव सामर्थ्यं ततो दुःखातरं नु किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्ये महीं तस्मादुत्तिष्ठ कौन्तेय युद्धय कृतनिश्चय सुख दुःखे समे कृत्वा लाभालाभौ जया जयो ततो युद्धय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते अभिहिता सांख्ये बुद्धिर्योगे त्वैमं शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहस्यसि नेया विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमभ्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः
एकेह कुरुनन्दन बहुशाकायनन्ताश्च बुद्धयो व्यवसायिनां यामिमं पुष्पितं वाचं प्रवदन्ति अविपश्चित वेदवादरता पार्थ नान्यदस्तीति वादिना कामात्मान स्वर्गपर जन्मकर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया अपहृतचेतसं व्यवसायात्मिका बुद्धि समाधौ न विद्यते त्रैगुण्यो विषया वेदा निश्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानत कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्धयो समो भूत्वा समत्वं योग उच्यते दुरेण हि यवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्छ कृपणः फलहेतव बुद्धियुक्तो जहातीह उभेषु कृत दुष्कृते तस्मात् योगाय युज्यस्य योगकर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्ति अनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधौ अचला बुद्धिस्तथा योगम् अवाप्स्यसि अर्जुन उवाच स्थिता प्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थिताधि किं प्रभाषेत किम् आशित व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगत आत्मानेवात्मना तुष्टा स्थिता प्रज्ञस्ततोच्यते दुःखेषु अनुद्विग्ना मनः सुखेषु विगता स्पृहा वीतरागभयक्रोधा स्थिता धीर्मुनिरुच्यते या सर्वत्र नाभिस्नेहस्तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मो अङ्गानि वा सर्वसा इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो हि अपि कौन्तेय पुरुषस्य विपश्चित इन्द्रियाणि प्रमादीनि हरन्ति प्रशभं मनः तानि सर्वाणि संयम्य युक्ताशिथा मत्परा वसेहि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहः स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियश्चरन् आत्मवाक्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिर्पर्यावतिष्ठते नास्ति बुद्धिरव्युत्थास्य न च युक्तस्य भावना न च भावयत शान्तिर् अशान्तस्य कुतः सुखम् इन्द्रियाणं हि चरतं यन्मनो अनुविद्यते तदस्य हरति प्रज्ञं वायुर्नावम् इवां पशि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जगति संयमी यस्यां जगति भूतानि सा निशा पश्यतो मुने अपूर्यमानम् अचलप्रतिष्ठं समुद्रम् आप प्रविश्यति यद्वत् ताद्वत् कर्मायं प्रविश्यन्ति सर्वे तद्वत् कामायं प्रविश्यन्ति सर्वे सशान्तिम् आप्नोति न कामकामी विहाय कामन् य सर्वः पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कार सशान्तिम् अधिगच्छति एष ब्रह्मी स्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा श्याम् अन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम तृतीयोऽध्यायः
हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ज्ञायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानं कर्मयोगेन योगिनं न कर्मणाम् अनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समाधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठति अकर्मकृत् कार्यते हि अवशः कर्म सर्वप्रकृतिजैर्गुणे कर्मेन्द्रियाणि संयम्य य अस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते। यस्त्व इन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियाणि कर्मयोगम् अशक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो हि अकर्मणः शरीरायत्रापि चाते न प्रसिद्धेत् अकर्मणः। यज्ञार्थात् कर्मणो अन्यत्र लोकोऽयं कर्मबन्धन तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सः यज्ञ प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेश प्रसविष्यध्वम् एषवोस्त्व इष्टकामधुक् देवान् भावयथानेन ते देव भावयतु वा परस्परं भावयन्तः श्रेयःपरम् अवाप्स्यत। इष्टान् भोगान् हि वो देव दास्यन्ते यज्ञभाविता धैर्यदत्तान् अप्रधायभ्यो यो भुङ्क्तेस्तेन एव स यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वा अघं पाप ये पचन्त्यात्मकारणात्। अन्नाद्भवति भूतानि पर्जन्यादन्नसम्भव यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्मक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हय अघायुरिन्द्रियारामो मूकं पार्थ स जीवति यस्त्वात्मा रतिरेव स्यात् आत्मतृप्तश्च मानव आत्मनि एवाच सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्तो न कृतेनेह कश्चन न चस्य सर्वभूतेषु कश्चिदर्थव्यपाश्रय। तस्मात् असक्तः सततं कार्यं कर्म समाचर असक्तो हि अचरान् कर्म परम् आप्नोति पुरुषः कर्मणैव संसिद्धिम् आष्टितः जनकादया लोकसङ्ग्रहमेवापि सम्पश्यान् कर्तुमर्हसि यद्यत् आचरति श्रेष्ठस्तत्तत् एवेतरो जनः शायत् प्रमाणं कुरुते लोकस्तत् अनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्माणि यथान्द्रिय मम वर्त्मानुवर्तन्ते मनुष्य पार्थ सर्वशः उत्सिदेयुरिमे लोका न कुर्यं कर्म चेदहं सङ्कर्ष्य च कर्तव्यम् उपाहन्याम् इमा प्रजा सक्ता कर्मणि अविद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जानेत् अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहम् इति मन्यते तत्त्ववित्तो महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढ सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्नां
विचालयेत् मयि सर्वाणि कर्माणि सन्न्यासस्य त्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वर ये मतमिदं नित्यं अनुतिष्ठन्ति मानवा श्रद्धावन्तो अनसूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वयेतादभ्यासूयन्तो नानुतिष्ठति मे मतं सर्वज्ञानं विमूढांस्तान् विद्धि नास्तान् अचेतसा सादृशं चेस्तते स्वस्य प्रकृतेर्ज्ञानवानपि प्रकृतिं यन्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशम् आगच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मनो विगुण परधर्मान् स्वनिष्ठतात् स्वाधर्मे निधनं श्रेय परधर्मो भयावहम् अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छानपि पार्ष्णेय बलादिव नियोजित श्रीभगवानुवाच कामेश क्रोधेश रजोगुणसमुद्भव महाशनो महापाप्मा विद्येनम् इह वैरिणम् धूमेन व्रियते वाग्निर्यथा धार्षो मलेन च यतोल्बेनावृतो गर्भस्तथा तेनेदम् अवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय पुरेण नलेन च इन्द्रियाणि मनोबुद्धिराश्यतिष्ठा न मुच्यते एतैर्विमोहयति एष ज्ञानमवृत्य देहिनं तस्मात् त्वम् इन्द्रियाण्यादौ नियाम्य भरतर्षभ आत्मानं प्रजाह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु स एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानम् आत्मना जहि शत्रुं महाबाहो कामरूपं दुःशासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्ण माताजी। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अतः दिव्यज्ञान नाम चतुर्थाध्यायः। श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राहम् अनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्ट परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् ममादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्।
न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येद् अकर्मणि च कर्म यः समबुद्धिमान् मनुष्येषु स युक्तकृत्स्न कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तामहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यचित्तात्मा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्न्यौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिना पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वानीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यत्तयः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्य यज्ञस्य कुतोऽन्य कुरु सत्तमम् एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञ परन्तप सर्वकर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषानि द्रक्ष्यस्य मन्यतो मयि अपि चेदपि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तदा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धं कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतीन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्संज्ञानासीनात्मनः चित्त्वैवं संशयं योगम् आत्तिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दिव्यज्ञानयोगो नाम चतुर्थोऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे
श्री श्री राधा गोविंद की जय। धन्यवाद माता जी। हरे कृष्ण। अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यश्रेय एतयोरेकं तान्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयस्य करः उभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथक् बाल प्रवादन्ति न पण्डिता एकम् अपि अस्थितः सम्यक् उभयोर्विन्दते फलं यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यपश्यति शपश्यति सन्न्यासस्तु महाबाहो दुःखमप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विचिदात्मा जितेन्द्रिय सर्वभूतात्मभूतात्मा कुर्वन् अपि न लिप्यते न वा किञ्चित् करोमीति युक्तो मान्येत तत्त्ववेत् पश्यान् शृण्वान् स्पृशान् जिघ्रान् अश्नान् गच्छान् स्वपन् स्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मणि आद्याय कर्माणि सङ्गं त्यक्त्वा करोति य लिप्यते न स पापेन पद्मपत्रम् इभाम्बश कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिना कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तकर्म फलं त्यक्त्वा शान्तिम् आप्नोति नैष्टिकीम् अव्युक्तकामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यासस्यस्ते सुखं वसि न वा द्वारे पुरे देहि नैवा कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वाभवस्तु प्रवर्तते न दते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेनामुह्यन्ति जान्तवः ज्ञानेन तु तदज्ञानं येषं नाशितम् आत्मना तेषम् आदित्यवं ज्ञानं वज्ञानं प्रकाशयति तत्परं तद्बुद्ध्यस्तत् आत्मानस्थान्निष्ठस्तत्परायण गच्छन्ति पुनरावृतं ज्ञानानिरुद्धा कल्मषा विद्या विनयसम्पन्ने ब्रह्मणे गविहस्तिनि सुनि चैव स्वपाके च पण्डितः समदर्शिन इहैवातैर्चिता सर्गो येषां सम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्माणि ते स्थिता न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्माविद् ब्रह्मणि स्थितः बाह्यस्पर्शे स्व असक्तात्मा विन्दति आत्मानि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते ये हि संस्पर्शज भोग दुःखयोनय एव ते अधि तवन्तः कौन्तेय न तेषु रमते बुधा शक्नोति हैव या सोढुं शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः यो अन्तः सुखो अन्तरा आरमस्तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं रसया क्षीणकल्मष छिन्नद्वैत यथात्मानं सर्वभूताहिते रतः कामक्रोधविमुक्तानं यतीनां यतचेतसम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यां चक्षुश्चैवान्तरे भ्रुवो प्राणपानौ समौ कृत्वा न शभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायण विगते च भयक्रोधो
यः सदा मुक्त एव स भोक्तारां यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण माताजी। ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवान् उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्निचा न नि- न निरग्निच निर्नचाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मानः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तदा मानावमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनः सुहृन्मित्रार्युदासीन मध्यस्थ मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीरापरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासानमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजिनशु चैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मा विशुद्धये समं कायासिरोग्रीवं धारयन्नाचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशाश्चानवलोकयन् प्रशान्तात्मा विगतिभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानां योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तथा यदा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसंज्ञितम् स निश्चयेन योक्तव्यो योगो निर्वण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्यासमन्ततः शनैरुपरमेत बुद्ध्वा धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो न्यैतत् आत्मन्यैव वशं नयेत्
प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतामकल्मषम् युञ्जन्नेवं सदात्मानां योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते स्तमात्मानां सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकृत्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येव सर्वत्र समं पश्याति योजना सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्तराम् चञ्चलं हि मनः कृष्ण प्रमादी बलवदृढं तस्याहं निग्रहं मन्ये वयोरिवासु दुष्करं श्रीभगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्रापा इति निमतिः वश्यात्माना तु यतत शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति हि श्रद्धयोपेत योगच्छ लिकमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति तच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पदि एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेतानाह्युपपद्यते श्रीभगवान् उवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव प्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धिकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धवान् भजते यो मां समे युक्ता तमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा हरे सुचरिता कृष्ण हरे कृष्ण श्री कृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता सप्तमोऽध्यायः विज्ञानयोगः श्रीभगवानुवाच मय्यासक्तं मनः पार्थ योगं युञ्जन् मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं च विज्ञानम् इदं वक्ष्याम्यशेषतः यत् ज्ञात्वा नेय भूयोऽन्यत् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद् वा यदति सिद्धये यततामपि सिद्धानां कश्चिन्नां वेत्ति तत्त्वतः भूमिरापो नलो वायुः कं मनोधु बुद्धिरेव च अहंकार इतीयं मे भिन्ना प्रकृतिरष्टधा अपर्यय वितस्वान्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणि त्युपधारय अहं कृत्स्नं जगतः प्रभव प्रलयस्तथा
मत्तः परन्तरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहं मूर्च्छु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दश्चे पौरुषं ऋषु पुण्यगन्धपृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां इति पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्मि नामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव स्यात् सात्विका भावा राजस्थानश्चास्मये मत्त एव तितान् विद्धि न त्वं तेषु ते मयि त्रिभिर्गुणामय्यै भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययं दैवी हेषा गुणमयी मम मायायुद्धरत्यया मामेव ये प्रपद्यन्ते मामैतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपदन्ते नराधमाः मायया बहृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन पार्थो जिज्ञासु अर्थार्थी ज्ञानी च भरतर्षभा तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽध्यर्त्यम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानित्वात्मैन मे मतम् आस्थितः स हि युक्तात्मा मामेह स्वानुत्तमं गतिम् बहूनां जन्मनामन्ते ज्ञानवान् माम प्रपद्यते वासुदेवः सर्वमिति समात्मा सुदुर्लभः कैवस्थैहृतज्ञाना प्रपद्यन्तेऽन्य देवताः तं तं नियम स्थाय प्रकृत्या नियता स्वया यो यो यां तमुं भक्ताः श्रद्धयोर्चित्तु इच्छति तस्याचलं श्रद्धां तामेव विदध्याम्यहं सताया श्रद्धया युक्ताः तस्याराधनमीहते लभते च ततः कामां मयैन विहितान् हितान् अन्तवत्तु फलं तेषां तपवत्यल्पमेधसां देहान् देव यजोद्वन्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यते मम बुद्धयः परं भावमजानन्तो मामाव्यय उन्नतमं नाहं प्रकाश्य सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको माम जमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु ते वेदन कश्चन इच्छाद्वेषं समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप तेषां त्वगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहो निर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म कृत्स्नम् अध्यात्मा कर्म चाखिलं भूतादि दैवं मां साधियज्ञं च ये विदुः प्रयाणकाले च मां ते विद्युर्युक्त चेतसः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे योगो नाम सप्तमोऽध्यायः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे श्री कृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता
अष्टमोऽध्यायः अक्षरपरब्रह्मयोगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मानं किं कर्म पुरुषोत्तम आदिभूतं च किं प्रोक्तम् आदिदैवं किमुच्यते आदियज्ञं कथं कोत्र देहेऽस्मिन् मधुसूदनः प्रयाणकाले च कथं ज्ञेयोऽसि यतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्म उच्यते भूतभावोद्भव करो विसर्ग कर्म संजितः आदिभूतं कक्षरो भाव पुरुषाश्चाति दैवतम् आदियज्ञोऽहमेव पात्रः देहभृताम्बर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्य संशयः यं यं वापि स्वनं भावं त्यजन्ते कलेबरं तमेवैति कौन्तेय सदा तद्भाव भावितः तस्मात् सर्वेषु कालेषु ममानुस्मरं युध्यच्छ मय्यर्पितमनो तमो बुद्धिः मामे वैश्यस्य संशयः अभ्यासयोगो युक्तेन चेतसा नान्यगामिनः परं पुरुषदिव्यं याति प्राधान्य चिन्तयन् कविं पुराणम् अनुशासितारम् अनुरणीयांस मनुस्मरेज्य सर्वस्य तातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्ता योगबलेन चैव भ्रूहोर्मध्ये प्राणमवेश्य सम्यक् संयं परं पुरुषमैति दिव्यं वेदविदो वदन्ति विशन्ति यद् अयो वितरागाः यद्विच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वधर्माणि संयम्य मनोहृदि निरुध्य च मूर्ध्याश्च धाम्यात्मनः प्राणम् आस्थितो योगधारणं यो ओमित्येक्षाक्षर ब्रह्म व्याहरन् मामनुस्वरन् यः प्रयाति त्यजान् देहं स याति परमां गतिम् अनन्यचैव सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तः स योगिनः मामुपेत्य पुनर्जन्म दुःखालय अशाश्वतं प्राप्नुवन्ति महात्मनः संसिद्धिं परमाङ्गता आब्रह्मण भुवना लोका पुनरावृत्ति नोर्जुन मामुपेत्यु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् आहार्य ब्राह्मणो विदुः रात्रिं युग सहस्रतानां ते होरात्राविदो जनाः अव्यक्तादव्यक्तसर्वाः प्रभवन्त्याः परागमे रात्रागमे प्रलीयन्ते तत्रैव्याव्यक्त संजते भूतग्रामस्य एवायं भूत्वा प्रलीयते रात्रागम्ये वशः पार्थ प्रभवत्य हरागमे परस्तास्मात् भावोऽन्यो व्यक्तो व्यक्तश्च सनातनः यः सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तो चरो युक्तः तमाहु परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः पार्थ भक्त्या लभ्य तस्वनन्यया यस्य स्थानि भूतानि येन सर्वमिदं ततं यत्र काले आवृत्तिं चैव योगिनः प्रयतायान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरिह शुक्लः षण्मासा उत्तरायणं तत्र प्रयात गच्छन्ति
ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रामसं ज्योतिः योगी प्राप्य निवर्तते शुक्ल कृष्ण गतिह्येते जगतश्वा शाश्वते मते एकया यच्चनावृत्तिम् अन्यया न वर्तते पुनः नैते श्रुति पार्थ जानान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगो युक्त भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रतिष्ठितम् अत्येति तत्सर्वम् इदं विदित्वा योगी परन्स्थानमत्पैति चाद्यम् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर परब्रह्म योगो नाम अष्टमोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण। हरे कृष्ण माताजी। श्री भगवान उवाच इदं तु ते द्वैतं प्रवक्ष्यामि अनसूयवे ज्ञानं विज्ञानप्सितं यज्जत्वं मोक्षये सुभग राजविद्यः राजगुह्यं पवित्रम् इदमुत्तमम् प्राच्यवस्कुमं धर्मं सुसुखं कर्तुम् अव्ययम् अशद्रान पुरुष धर्मस्य परं तप अपर्यापि मां निवर्तन्ते मृत्युसंसारवर्तमाने मया तदम् इदं सर्वं जगत् अव्यक्तामूर्तेन मत्स्थानि सर्वभूतानि न च अहं तिष्ठम् अवस्थितः न च मत्स्थानि भूतानि पश्यामि योग ऐश्वर्यं भूतविन च भूतस्थो मामत्मा भूतभवानः यतोऽकशस्थितो नित्यं वायुः सर्वत्र भूमः तथा सर्वाणि भूतानि मत्स्थानि तु परया सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामेकं कल्पक्षये पुनस्तानि कल्पदौ विश्राजमेऽहं प्रकृतिं स्वमवस्थाप्य विश्राजमि पुनः पुनः भूतग्रमम् इमं कृष्णम् अव्यस्य प्रकृतेव सत् न च मम तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनः सक्तं तेषु कर्मसु मयदक्षेण प्रकृतेषु यते सचरचरम् हेतुनानेषु कौन्तेय जगति परिवर्तते अवजनन्ति मां मूढा मानुषं तनुमाश्रितं परं भवमवजनन्तो मां भूतमहेश्वरम् मोक्षस्य मुखकर्मणो मोहेन विच्छेति सः राक्षसीम् असुरीं चैव प्रकृतिं मोहेनाश्रित महात्मानस्तु मां पार्थ दैवं प्रकृतिमाश्रित भजन्ते अनन्यमानसो ज्ञानबुद्धिम् अव्ययम् सततं चिन्तयन्तो मां यथा नश्चिदवर्त नामस्यान्तस्य मां भक्त्या नित्ययुक्तो उपासते ज्ञानयज्ञेन चापि अन्ये जन्तु माम् उपासते एकत्वेन प्रकृत्वेन बहुधो विश्वतो मुखम् अहं क्रतुरहं यज्ञस्वदहम् अहम् अशुभम् मन्त्रहम् एव जामि अहं हुतम् पिताहमस्य जगतो मता दत्ता पितामहः वेद्यं पवित्रम् ओङ्कार ऋक्सम यजुरेव च गतिर्वार्ता प्रभुसाक्षि निवशास्त्रनं श्रुतो प्रभवाप्यलयास्तान्नं निधानं बीजम् अव्ययम् तापमेहमहं वर्षं निगहनं उत्सर्जमि च अमृतं चैव मृत्युश्च सदसच्चहम् अर्जुन त्रैविद्यमं समपहपूतपाप यज्ञैस्त्वस्वगतिं प्रतीयन्ति ते पुण्यमसिन्द सुरेन्द्रलोकम् अस्माद् दिव्यं दिविदेव भोगम् तीर्थं भुक्त्वा सर्वलोकं विशीलं किंशे पुण्यमार्तलोकं विश्रान्ति एवं त्रयधर्ममनुप्रपन्ना गता गता कामकामालवते अनन्येन चिन्तयन्तो मां ये ज्ञानपर्युपासते तेषां निभयुक्तानां योगक्षरं वहाम्यहम् ते अपन्यदेवतावक्ता यजान्ति शुद्धयान्वित ते ममेव कौन्तेय यजान्ति अविद्यपूर्वकम् अहं हि सर्वयज्ञानां मुक्तिश्च प्रभुरेव च न तु माम् अभिजनन्ति तत्त्वेनश्च वन्ति ते यति देवं रजदेवं पितान्यति पिताव्रतः भूतानि यति भूतते यति मां यजुनापि मम आत्म्यं पुष्पं पहयन्तो यं मे भक्त्या प्रयच्छति तदहं भक्ति उपहार्थमस्नादे प्रयतत्मनः यत्करोषि दास्नासि यज्जुहोषि ददास्यत् यत्तपस्यासि कौन्तेय तत्कुरु समदार्पणम् शुभ पहलेरेव मोक्षे कर्म बान्धिने संन्यस्य योगयुक्तात्मा विमुक्तो माम् उपस्यसि समोहं सर्वभूतेषु न मे द्वेषस्ति न प्रिय ये भजति तु मां भक्त्या मय्यते तेषु चाप्यहम् अपि चेतस्य दुराचारो वदते माम् अनन्यभक् सदुर् एव च मान्वित्य सम्यक् भविष्यसि सः किंस्त्वं भवति धर्मात्मा तस्मात् शान्तिं निगच्छति
कौन्तेय प्रतजिनीः नामे भक्त्या प्रणश्यति मां हि पार्थ विपश्चित्य ये अपि सूयपापयोनः तृतीयो वैश्वस्तथा शूद्रस्ते अपि यान्ति परं गतिम् किं पुण्यैर्ब्रह्मणा पुण्यभक्ता राजस्यस्ततः अनित्यम् असुखं लोकमिमं प्रापय भजस्व माम् मम मन्मानभव मद्भक्तो मद्यजि मां नमस्कुरु मामेव शेषि युक्त्वा एवम् आत्मानं मत्परया नः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यानां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे राजविद्या राजगुरु योगो नाम नवमोऽध्यायः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण माताजी। ओम श्री कृष्ण परमात्मने नमः। अथ दशमोऽध्यायः भगवद्विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वसः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समत्येषु सर्वपापैः प्रमुच्यते बुद्धिज्ञानमसम्मोहः क्षमा सत्यं दमः समः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानं मत्त एव पृथक्विताः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमाः प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो विकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतः प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयामि आत्मभावस्तो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा वसितो देवलो व्यासः स्वयं चैव प्रविशि मे सर्वमेतत्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावन भूतेशा देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वं तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन् मया विस्तरेणात्मनो योगम् विभूतिं च जनार्दना भूयः कथयः तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवान् उवाच हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशमां मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नरदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमास्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुको प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यातसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं
मृगाणां च मृगेन्द्रोऽहं वैनतेयस्य पक्षिणाम् पवनः पवतामस्मि रामः सहस्रवृतामहं झषाणां मकरश्चास्मि स्रोतसामस्मि जानवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुना अध्यात्मविद्या विद्यानां वादः प्रवदतामः अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयो कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवस्य भविष्यता कीर्तिश्रीवाक्चनारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत्सामा तथा साम्नां गायत्रीं छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं कृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुसना कविः दण्डोदमेतामस्मि नीतिरस्मि जिगीषता मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्सात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तपा एतदुद्देश्यतः प्रोक्तो विभूतिर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंससम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टाप्याहमिदं कृष्णम् एकांसेन स्थितो जगतो ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भगवद्विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। ओम श्री कृष्ण परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपसन्दर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्तयोक्त्वं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरसो मया तत्त्वः कमलपत्राक्ष महात्म्यामपि चाप्ययम् एवमेतत्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमं मन्यसे तच्चक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवान् वाच पश्य मे पार्थरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्चादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्चात्य सचराचर मम देहे गुडाकेश इच्छान्यद्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा हृषीकेशो एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनं अनेकदिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपतुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकथा अपत्स्य देवदेवस्य शरीरे पाण्डवस्तथा ततस्य विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तः पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्ताननर्काद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वतधर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं
पश्यामि त्वं दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमं तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमेहि त्वां सुरसङ्गा विशन्ति केचित् भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च सात्या विश्वेस्मिनो मरुतश्चोष्मपाश्चा गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्टा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि च समं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहस्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विसन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विसन्ति नासाय समृद्धवेगाः तथैव नासाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे कृसमाना समन्ता लोकान् समग्रान् वदनैर्ज्वलब्धिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रपतन्ति विष्णु आख्याहि मेघो भवानुग्ररूपो नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष राज्यं समृद्धम् मयैवैते निहिता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युध्य स्वजेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वसनं केशवश्चाप् कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सदस्कृतं भीतः प्रणम्याम् अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवासा त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परं च धामा त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणस्य शाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् ततः पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्त्वं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावः सार्थमसत्कृतोऽपि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तक्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीय न त्वत्समोऽस्तप्यधिकः कुतोऽन्यो लोकत्रये अप्यप्रतिमप्रभाव
तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियाय अर्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवासा किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाध्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनेन दानेन च क्रियाभिर्तपोभिरुग्रैः एवं रूप शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृन्ममेदं व्यपेतभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्याम् सञ्जय उवाच इत्यर्जुनं वासुदेवस्तदोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवान् उवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेच्यया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्या अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यस्य मामेति पाण्डवा ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप संदर्शन योगो नाम एकादशोऽध्यायः हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे श्री राधा गोविंद की जय हरे कृष्णा थैंक यू माता जी हरे कृष्ण Hare Can Krishna you Mataji. share the document, Mataji? Hare Krishna Mataji. Yes, Mataji. Okay. I'll stop staring. Okay, okay, Mataji. Thank you, Mataji. Hare Krishna Mataji. Hare Krishna Mataji. Arjuna Uvacha Evam Satata ये भक्तास्त्वं पर्युपासते ये चापि अक्षरम् अव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मया वेशमनो ये मम नित्ययुक्त उपासते श्रद्धया परिरूपेतस्ते मे युक्ततमां नताः ये त्वाक्षरम् अनुद्वेषम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धिः ते प्रभवन्ति मामेव सर्वभूतहिते रतः क्लेशोऽधिकतरस्तेषाम् अव्यक्ता चित्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देववादैरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्तो उपासते
तेषामहं समुद्धर्तं ऋतु संसारसागरः भवामि न चिरापारं मया वेशितचेतसां मया एव मनद्वस्त्व मयपद्यं निवीक्षय निवसिष्यसि मय्येव तव ऊर्ध्वं न संशयः अथा चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अव्यासयोगेन ततो मां जातुं धनञ्जय अव्यासप्रसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि पूर्वं सिद्ध्यवाप्यसि अथैतदपि असक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुर्यात्मावान् श्रेयो हि ज्ञानम् अभ्यासज्ञानं ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागस्त्यागस्यान्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समादुःखसुखं शमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः मे प्रियः यस्मान्नो ज्योति लोको लोको ज्योति इच्छयः हर्षामर्षभयोद्वेगैर्मुक्तः स च मे प्रियः अनिपेक्ष सुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समसत्र च मित्रे च तथा मानपमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तु स्थिरमौनि सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः हेतुधर्मात्मकम् इदं यथोक्तं पर्युपासते श्रद्धया न मत्परमा भक्तास्तेतीव मे प्रियः इति श्रीमद्भगवद्गीतासु उपनिषत्सु विद्यानां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण माता जी। हरे कृष्ण माताजि। अथ त्रयोदशोऽध्यायः अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रज्ञं क्षेत्रम् इति अभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्सम तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुम् अद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिर अभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्न सदुच्यते सर्वतः पाणिपादं तत् शिशिरोमुखं सर्वतः श्रुतिमल्लोके
सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मात् तद्विज्ञेयं सूक्ष्मात् अविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तम् इव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णुः प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य तिष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवम् अजानन्तः श्रुत्वान्ये उभयो उपासते श्रुत्वान्येभ्यो उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्वनिविनश्यन्तः यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि न्यस्तन् आत्मानं ततो याति पराङ्गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान्निर्गुणत्वात् परमात्मा अव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यन्ति ते परा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रज्ञयोगविभागयोगो नाम त्रयोदशोऽध्यायः हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे अथ चतुर्दशोऽध्यायः श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे
परां सिद्धिम् इतो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजप्रदपिता सत्त्वं रजस्तम इति गुणः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् अनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकौ विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तस्मात् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजकर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद् विवृद्धिं सत्त्वमुच्यते सत्त्वमित्युत लोभप्रवृत्तिरारम्भ कर्मणामशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमं विदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतः स्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यैत्रीन् देही देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् भवति प्रभो किमाचरः कथं चैतां स्त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवम् योऽवतिष्ठति नेङ्गते समदुःखसुख स्वस्थ समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः तुल्यो मित्रारपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे
हरे कृष्ण माताजी। हरे कृष्ण माताजी। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वं अदाशाक्यम् अश्वत्थामप्रभुरवे चन्द्रं चिकित्स्य कर्णानि यस्तं वेद स वेदवेत् अदाश्चोर्ध्वं तस्य शाखा गुणा प्रविद्या प्रबलाः अदास्य मूल्यान्नानुशान्ततानि कर्मानुबन्धीनि मनुष्यलोके नारूपमस्य तथा फलप्यते नान्तो न चादिर्न न च सम्प्रस्तुतः अश्वत्थाममेनं सुहृदमूल्यम् असङ्गाशास्त्रेण दृढेन चित्वा तथा पदं तथा वर्गितव्यं यस्मान् वदन निवर्तन्ते भूय तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रस्तुस्पुराणि निर्माणमोह चिदसङ्गदोष अध्यात्मनित्य विनिवृत्तकामि द्वन्द्वैर्विमुक्त सुखदुःखसंज्ञ तच्चान्त्यमुदः पदम् अव्ययं तत् नातद्भाष्यते सूर्यो न शशङ्को न पावक यद्गत्वा न निवर्तन्ते तद् ब्रह्म परमं मम मम विंशजीवलोके जीवभूता सनातनं मनः शास्त्रेन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद् अवाप्नोति यच्चाप्युत्कर्मीश्वरः इति सम्यक् वायुर्गन्धनिवाक्षयत् श्रोत्रं चक्षुस्पर्शनं च रसनं एव च अधिष्ठाय मानस्य विषयानुपसेवते उत्क्रामान्तं स्थितं वापि गुञ्जनं मग्नवृतं विमुदनं पश्यन्ति जन चक्षुः वेदान्तो योगिनस्य न पश्यन्ति आत्मानि अवस्थितां वेदान्त अप्यत्प्रत्मानो नैनं पश्यन्ति अचेतसः यदादित्यगतं तेजो जगद्भाष्यते यखिलं यच्चन्द्रं यच्चग्नो तत्तेजो विधिमामकं त्वमविश्य च भूतानि जगन्यहम् ओजस पुष्णामि च सदिः सर्वसमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्रपन्नः संयुक्तः पश्याम्यहं चतुर्विधं सर्वस्य च हृदि सन्निविष्टो मता स्मृतिर्ग्राम अपोहनं च वेदश्च सर्वैरहमेव वेदो वेदान्तपि वेदवदेव चाहं देवमन्यपुरुषलोके पक्षिलो चक्षर इव च अक्षर सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमा पुरुषस्तवान्यपात् परमात्मेति उद्धर्ता विलोकत्रयमविश्य विवर्त्य व्यय ईश्वर यस्माक्षरमतीतोऽहमक्षरदपि चोत्तमः अतोऽस्मिन् लोके वेदे च प्रतीतिः पुरुषोत्तमः यमम् एवम् असमूर्धो जनार्दन पुरुषोत्तमः स सर्वविधिभजत मां सर्वभवेन भारत दिव्यत्मां शास्त्रमिदमुक्तं मायङ्गः एतद्भूतं बुद्धिमां शत्कृता कृतस्य भारत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण माताजी। हरे कृष्ण। हरे कृष्ण माताजी। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्रीभगवान् उवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगाव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जनम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदम् आसुरीं दैवी सम्पद्विमोक्षस्य निबन्धायासुरीमता मासुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतौ सर्गौ लोकेऽस्मिन् दैवासुर एव च दैवो विस्तरशः प्रोक्त आसुरीं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च ज्ञानाना विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतीश्वरम् परास्परसम्भूतं किमन्यत् कामाहैतुकम् एतां दृष्टिम् अवस्तभ्यो नष्टात्मानो अल्पबुद्धयः प्रभवान्त्य उग्रकाम क्षयाय जगतो हिताः
काममाश्रित्य दुष्पूरं दम्भामानमदान्विताः मोहात् गृहीत्वा सद्ग्राहन् प्रवर्तन्ते शुचिव्रताः चिन्तामापरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोग परमा एताद्विति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधापरान्यः ईहन्ते कामभोगार्थम् संचयान् इदमाद्या मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमास्तिदमपि मे भविष्यस्ति पुनर्धनम् असौ मया हतः हन्यिषे चापरान्नपि ईश्वरो अहमं भोगी सिद्धोऽहं बलवान् सुखी आढ्यो बीजान्वान् अस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दस्यामि मोदिष्य इत्यज्ञाना विमोहिताः अनेकचित्तविभ्रान्ता मोहाजाला समावृतः प्रसक्तः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितः स्तब्धा दानमानामदान्विताः यजन्ते नाम यज्ञास्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मा परदेहेषु प्रद्विषन्तोऽभ्यसूयकः तानाहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपमैजाश्रमाशुभान् आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामाप्राप्यायित्वा कौन्ते यततो यन्त्य अधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत एतैर्विमुक्तिः कौन्तेय तमोद्वारैस्त्रिभिर्नरः अचरात्यात्मना श्रेयस्ततो याति परां गतिम् ये शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिम् अवाप्नं गतिम् तस्मात् शास्त्रं परमं ते कार्याव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पत्तिभागयोगो नाम षोडशोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे ॐ श्री परमात्मने नमः अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य युदन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः श्रीभगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो श्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ते ये तपो जनाः दम्बाहङ्कारसंयुक्ताः कामरागाबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्यं सुखप्रीतिविवर्धनाः रस्या स्निग्धा हृद्या आहारा सात्विकप्रियाः कट्वं लवणमात्युष्णा तीक्ष्णरूक्षा विदाहिनः आहारा राजसस्येष्ट दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टामपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो
विधि दृष्टो य इज्यते यष्टव्यामेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्धामपि चैव यत् इज्यते भरतश्रेष्ठा तं यज्ञं विद्धि राजसं विधिहीनाम सृष्टानं मन्त्रहीनाम दक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजकुरुप्राज्ञा पूजनं शौचमाजवं ब्रह्मचर्यामहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मा विनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदहि प्रोक्तं राजसंचलमध्रुवं मूढग्राहेणो नात्मनो यत् पीडया क्रियते तपः परस्योत्साधनार्थं वा तत्तामसमुदाहृतं दातव्यामिति यद्दानं क्रियतेनुपकारिणे दे- देशे काले च पात्रे च तद्दानं साधिकं स्मृतं यत् यत् प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशो त्रिविधः स्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादोमित्युदाहृत्य यज्ञदानातपः क्रियाः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिनां तदित्यानभिसन्धाय फलं यज्ञातपः क्रियाः दानक्रियाः दानाक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदति चोच्यते कर्म चैव तदर्थीयं सदित्येव सदित्येवाभिधीयते अश्रद्धयाहुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्यनो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तादशोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे ॐ श्री परमात्मने नमः अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक्केशि निषूदः काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्माफलत्यागं प्राहुस्त्यागं विचक्षणाः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानातपः कर्म न त्याज्यम् इति चापरे निश्चयं शृणु मे तत्र निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानातपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे यत् सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः मुक्तमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः नाद्वेष्ट कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि भृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्माफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेता न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ति प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानां तदा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक्चेष्टा दैवं चैवात्र पञ्चमं शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्ताराम् आत्मानां केवलं तु यः पश्यत्य कृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् नाहं न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म
त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिविधः कर्म चोक्तः करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च तदैव गुणभेदतः प्रोच्यते गुणसङ्ख्यानि यदा वच्छृणुतान्यपि सर्वभूतेषु येनैकम् अविभक्तं विभक्तेषु भावमव्यवीक्षते अविभक्तं विभक्तेषु तज्ज्ञानां विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानां नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तद्वत्सवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषितः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत् तामसमुच्यते मुक्तसङ्गो न हंवादी नृत्योत्साहसमन्वितः सिद्ध्यो निर्विराकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतः स्तब्धः शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्वेदं कृतेश्चैव गुणतस्त्रिविधं त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्मं अधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी तृतीया यया धारयते मनः प्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः पार्थ राजसी यया स्वप्नं भयं शोकादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तां च निगच्छति यत्र अग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियावेषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिराजवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्मा स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिगौरक्ष्यवाणिज्यं वैश्यकर्मा स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यदा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् अनियतं कर्म कुर्वाणाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र चिदात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तदाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो श्रुत्यात्मानां नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो व्युदस्य च विविक्तसेवी लग्भासि यत वाक्कायमानसः ध्यान
51 माताजी बुद्ध्या विशुद्धया युक्तो बुद्ध्यात्मानं हरे कृष्ण माताजी। हरे कृष्ण। ओम श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश ऋदुकेशनिषूदन। श्रीभगवान् उवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः त्याजं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानातपः कर्म न त्याजम् इति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानात् तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्यातु सन्न्यासः कर्मणो नोपपद्यते मोहः तस्य परित्याग तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्टि कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहवृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टं निष्टम् इष्टं च त्रिविधं कर्मणः फलं भवत्यत्यागिना प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानां तदा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः
तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च तदैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यतावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानां विद्धि सात्विकं पृथक्त्वेन तु यज्ञानां नाना भावान् पृथग्विदान् वेत्ति सर्वेषु बध्नानां विद्धि राजसं यत्तु कृत्स्नावदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्त्वमसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म न सा अहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत् तामसमुच्यते मुक्तसङ्गो न हम्बादि नृत्योत्साहसमन्वितः सिद्ध्यो निर्विराकारः कर्ता सात्विकमुच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिको लसः विषादी दीर्घसूत्री च कर्ता तामस समुच्यते बुद्धेर्वेतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थसात्विकी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थराजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थविपरीतांश्च बुद्धिः सा पार्थतामसी हृद्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थसात्विका यया तु धर्मकामाथा नृत्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थराजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थतामसी सुखं त्रिधानीं त्रिविधं शृणु मे परतर्षभा अभ्यासात् रमते यत्र दुःखान्तां च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मा बुद्धि प्रसादजं विषयेन्द्रिय संयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सात्वं प्रकृतिजैर्मुक्तं यथेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणा क्षत्रिया वेषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिराजवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मा स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानम् ईश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषिगौरक्षवाणिज्यं वैश्यकर्मा स्वभावजं परिचर्यात्मकं कर्मं शूद्रस्यापि स्वभावजम् स्वे संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वान्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत सर्वारम्भा हि दोषेण धूमेनाग्निर्वावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतः स्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तदाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानां नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषोऽव्युदस्य च विविक्तसेवी लघ्वासि यत वाक्कायमानसः ध्यानयोगापरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्वपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्पराः बुद्धियोगामुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारात् न शोष्यसि विनङ्क्षसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्य मिथ्य
नित्यस्या व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यसि स्वभावज्येन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यातरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यातमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यति सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं तेन तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति य इदमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन् मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टः स्यामिति मे मतिः श्रद्धवाननसूयश्च शृण्वद्यापि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा तत्प्रसादान् मया च्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एताद् गुह्यामहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादम् इममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजान् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो ध्रुवा नीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण माता जी, दंडवत प्रणाम। हरे हरे कृष्ण माता जी। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धु Hare Krishna. Thank you, co-host and participants. See you all in the next Ekadashi. Hare Krishna. Hare Krishna. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्ण। हरे हरे कृष्ण कृष्ण। माता जी।